प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तवासं स्मरे नित्य मयूकामार्थ सिद्धये प्रथमं वक्रतुंडं च एकदंतं द्वितीयकं तृतीयं कृष्णपिंगाक्षं गजवक्त्रं चतुर्थकं लंबोदरं पंचमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्र दूर्मवर्णं तदाष्टमं नवमं फलचंद्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तो गजाननम् द्वादशेतानि नामानि त्रिसंज्ञं यः पठे नरः नाच विघ्नभयं तस्य सर्वसिद्धिकरं ध्रुवम् विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रं मोक्षार्थी लभते गतिं जपेत् गणपति स्तोत्रं षड्भिर्मासे विफलं लभे संवत्सरेण सिद्धिं च लभते नत्र संशयः अष्टनं ब्राह्मणं च लिखित्वा यः समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशाय प्रसादता इति श्री नारद पुराणे संकष्टनाशनम् नाम श्री गणपति स्तोत्रं संपूर्णम्। गजवक्त्रं चतुर्थकं लंबोदरं पंचमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्र दूर्मवर्णं तदाष्टमं नवमं फलचंद्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तो गजाननम् द्वादशेतानि नामानि त्रिसंज्ञं यः पठे नरः नाच विघ्नभयं तस्य सर्वसिद्धिकरं ध्रुवम् विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रं मोक्षार्थी लभते गतिं जपेत् गणपति स्तोत्रं षड्भिर्मासे विफलं लभे संवत्सरेण सिद्धिं च लभते नत्र संशयः।
साष्टनं ब्राह्मणं च लिखित्वा य समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशाय प्रसादत। इति श्री नारद पुराणे संकष्टनाशनम् नाम श्री गणपति स्तोत्रम् संपूर्णम्। गजवक्त्रं चतुर्थकम् लंबोदरं पंचमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्र दूर्मवर्णं तदाष्टमं नवमं फलचंद्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तो गजाननम् द्वादशेतानि नामानि त्रिसंध्यं यः पठे नरः नाच विघ्नभयं तस्य सर्वसिद्धिकरं ध्रुवम्। विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रं मोक्षार्थी लभते गतिं। जपेत् गणपति स्तोत्रं षड्भिर्मासे विफलं लभे संवत्सरेण सिद्धिं च लभते नत्र संशयः। अष्टनं ब्राह्मणं च लिखित्वा य समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशाय प्रसादत। इति श्री नारद पुराणे संकष्टनाशनम् नाम श्री गणपति स्तोत्रम् संपूर्णम्। गजवक्त्रं चतुर्थकम् लंबोदरं पंचमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्र दूर्मवर्णं तदाष्टमं नवमं फलचंद्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तो गजाननं
पटे नरः नाच विघ्न भयं तस्य सर्वसिद्धिकरं ध्रुवम् विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रं मोक्षार्थी लभते गतिम् जपेत् गणपति स्तोत्रम् षड्भिर्मासे विफलं लभे संवत्सरेण सिद्धिं च लभते नत्र संशयः अष्टनं ब्राह्मणं च लिखित्वा य समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशाय प्रसादता इति श्रीनारदपुराणे संकष्टनाशनम् नाम श्रीगणपतिस्तोत्रम् सम्पूर्णम्। गजवक्त्रं चतुर्थकम् लंबोदरं पंचमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्र दूर्मवर्णं तदाष्टमं नवमं फलचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तो गजाननम् द्वादशेतानि नामानि त्रिसंज्ञं यः पटे नरः नाच विघ्नभयं तस्य सर्वसिद्धिकरं ध्रुवम् विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रं मोक्षार्थी लभते गतिम् जपेत् गणपति स्तोत्रम् षड्भिर्मासे विफलं लभे संवत्सरेण सिद्धिं च लभते नत्र संशयः अष्टनं ब्राह्मणं च लिखित्वा य समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशाय प्रसादता इति श्रीनारदपुराणे संकष्टनाशनम् नाम श्रीगणपतिस्तोत्रम् सम्पूर्णम्। च
एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकम् लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्र दूर्मवर्णं तदाष्टमम् नवमं फलचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननम् द्वादशेतानि नामानि त्रिसंज्ञं यः पठे नरः च विघ्नभयं तस्य सर्वसिद्धिकरं ध्रुवम् विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रं मोक्षार्थी लभते गतिं जपेत् गणपतिस्तोत्रम् षड्भिर्मासे विफलं लभे संवत्सरेण सिद्धिं च लभते नत्र संशयः अष्टनं ब्राह्मणं च लिखित्वा यः समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशाय प्रसादता इति श्रीनारदपुराणे संकष्टनाशनम् नाम श्रीगणपतिस्तोत्रं सम्पूर्णम्। गजवक्त्रं चतुर्थकम् लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्र दूर्मवर्णं तदाष्टमम् नवमं फलचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तो गजाननम् द्वादशेतानि नामानि त्रिसंज्ञं यः पठे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं ध्रुवम् विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रं मोक्षार्थी लभते गतिं जपेत् गणपतिस्तोत्रं षड्भिर्मासे विफलं लभे संवत्सरेण सिद्धिं च लभते नत्र संशयः अष्टनं ब्राह्मणं च लिखित्वा यः समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशाय प्रसादता इति श्रीनारदपुराणे संकष्टनाशनम्
नाम श्री गणपति स्तोत्रम संपूर्णम्। गजवक्त्रं चतुर्थकम् लंबोदरं पंचमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्र दूर्मवर्णं तदाष्टमं नवमं फलचंद्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तो गजाननम् द्वादशेतानि नामानि त्रिसंध्यं यः पठे नरः नाच विघ्नभयं तस्य सर्वसिद्धिकरं ध्रुवम् विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रं मोक्षार्थी लभते गतिं जपेत् गणपति स्तोत्रं षड्भिर्मासे विफलं लभे संवत्सरेण सिद्धिं च लभते नत्र संशयः अष्टनं ब्राह्मणं च लिखित्वा य समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशाय प्रसादता। इति श्री नारद पुराणे संकष्टनाशनम् नाम श्री गणपति स्तोत्रम् संपूर्णम्। गजवक्त्रं चतुर्थकम् लंबोदरं पंचमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्र दूर्मवर्णं तदाष्टमं नवमं फलचंद्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तो गजाननम् द्वादशेतानि नामानि त्रिसंध्यं यः पठे नरः नाच विघ्नभयं तस्य सर्वसिद्धिकरं ध्रुवम्
धनार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रं मोक्षार्थी लभते गतिं जपेत् गणपति स्तोत्रं षड्भिर्मासे विफलं लभे संवत्सरेण सिद्धिं च लभते नत्र संशयः अष्टनं ब्राह्मणं च लिखित्वा य समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशाय प्रसादतः इति श्रीनारदपुराणे संकष्टनाशनम् नाम श्रीगणपतिस्तोत्रं सम्पूर्णम्। गजवक्त्रं चतुर्थकम् लंबोदरं पंचमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्र दूर्मवर्णं तदाष्टमं नवमं फलचंद्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तो गजाननम् द्वादशे तानि नामानि त्रिसंज्ञं यः पठे नरः नाच विघ्नभयं तस्य सर्वसिद्धिकरं ध्रुवम् विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रं मोक्षार्थी लभते गतिं जपेत् गणपति स्तोत्रं षड्भिर्मासे विफलं लभे संवत्सरेण सिद्धिं च लभते नत्र संशयः अष्टनं ब्राह्मणं च लिखित्वा य समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशाय प्रसादतः इति श्रीनारदपुराणे संकष्टनाशनम् नाम श्रीगणपतिस्तोत्रं सम्पूर्णम्। गजवक्त्रं चतुर्थकम् लंबो
षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्र दूर्मवर्णं तदाष्टमम् नवमं फलचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननम् द्वादशेतानि नामानि त्रिसंज्ञं यः पठे नरः च विघ्नभयं तस्य सर्वसिद्धिकरं ध्रुवम् विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रं मोक्षार्थी लभते गतिं जपेत् गणपतिस्तोत्रम् षड्भिर्मासे विफलं लभे संवत्सरेण सिद्धिं च लभते नत्र संशयः अष्टनं ब्राह्मणं च लिखित्वा यः समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशाय प्रसादता इति श्रीनारदपुराणे संकष्टनाशनम् नाम श्रीगणपतिस्तोत्रं सम्पूर्णम्। गजवक्त्रं चतुर्थकम् लंबोदरं पंचमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्र दूर्मवर्णं तदाष्टमं नवमं फलचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननम् द्वादशेतानि नामानि त्रिसंज्ञं यः पठे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं ध्रुवम् विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रं मोक्षार्थी लभते गतिं जपेत् गणपतिस्तोत्रं षड्भिर्मासे विफलं लभे संवत्सरेण सिद्धिं च लभते नत्र संशयः अष्टनं ब्राह्मणं च लिखित्वा यः समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशाय प्रसादता इति श्रीनारदपुराणे संकष्टनाशनम् नाम श्रीगणपतिस्तोत्रं सम्पूर्णम्।
संस्मरे नित्य मयुकामार्थ सिद्धये। प्रथमं वक्रतुंडं च एकदंतं द्वितीयकं तृतीयं कृष्णपिंगाक्षं गजवक्त्रं चतुर्थकं लंबोदरं पंचमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्र दूर्मवर्णं तदाष्टमं नवमं फलचंद्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तो गजाननम् द्वादशेतानि नामानि त्रिसंध्यं यः पठे नरः नाच विघ्नभयं तस्य सर्वसिद्धिकरं ध्रुवम् विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रं मोक्षार्थी लभते गतिं जपेत् गणपति स्तोत्रं षड्भिर्मासे विफलं लभे संवत्सरेण सिद्धिं च लभते नत्र संशयः अष्टनं ब्राह्मणं च लिखित्वा य समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशाय प्रसादता। इति श्री नारद पुराणे संकष्टनाशनम् नाम श्री गणपति स्तोत्रं संपूर्णम्। एकदंतं द्वितीयकं तृतीयं कृष्णपिंगाक्षं गजवक्त्रं चतुर्थकं लंबोदरं पंचमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्र दूर्मवर्णं तदाष्टमं नवमं फलचंद्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तो गजाननम् द्वादशेतानि नामानि त्रिसंध्यं यः पठे नरः च विघ्नभयं तस्य सर्वसिद्धिकरं ध्रुवम् विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रं मोक्षार्थी लभते गतिं जपेत् गणपति स्तोत्रम् षड्भिर्मासे विफलं लभे संवत्सरेण सिद्धिं च लभते नत्र संशयः अष्टनं ब्राह्मणं च लिखित्वा य समर्पयेत् तस्य विद्या भवेत् सर्वा
इति श्री नारद पुराणे संकष्टनाशनम् नाम श्री गणपति स्तोत्रम् संपूर्णम्। गजवक्त्रं चतुर्थकम् लंबोदरं पंचमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्र दूर्मवर्णं तदाष्टमं नवमं फलचंद्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तो गजाननम् द्वादशेतानि नामानि त्रिसंज्ञं यः पठे नरः नाच विघ्नभयं तस्य सर्वसिद्धिकरं ध्रुवम् विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रं मोक्षार्थी लभते गतिं जपेत् गणपति स्तोत्रं षड्भिर्मासे विफलं लभे संवत्सरेण सिद्धिं च लभते नत्र संशयः। अष्टनं ब्राह्मणं च लिखित्वा यः समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशाय प्रसादता। इति श्री नारद पुराणे संकष्टनाशनम् नाम श्री गणपति स्तोत्रम् संपूर्णम्। गजवक्त्रं चतुर्थकम् लंबोदरं पंचमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्र दूर्मवर्णं तदाष्टमं नवमं फलचंद्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तो गजाननम् द्वादशेतानि नामानि त्रिसंज्ञं यः पठे नरः
च विघ्न भयं तस्य सर्वसिद्धिकरं ध्रुवम्। विद्यार्थी लभते विद्यां, धनार्थी लभते धनं, पुत्रार्थी लभते पुत्रं, मोक्षार्थी लभते गतिम्। जपेत् गणपति स्तोत्रम् षद्भिर्मासे विफलं लभे, संवत्सरेण सिद्धिं च लभते नत्र संशयः। अष्टनं ब्राह्मणं च लिखित्वा यः समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशाय प्रसादता। इति श्री नारद पुराणे संकष्टनाशनम् नाम श्री गणपति स्तोत्रम् संपूर्णम्। गजवक्त्रं चतुर्थकम्, लंबोदरं पंचमं च, षष्ठं विकटमेव च, सप्तमं विघ्नराजेन्द्र, दूर्मवर्णं तदाष्टमं, नवमं फलचन्द्रं च, दशमं तु विनायकम्, एकादशं गणपतिं, द्वादशं तो गजाननम्, द्वादशे तानि नामानि, त्रिसंज्ञं यः पटे नरः, नाच विघ्नभयं तस्य सर्वसिद्धिकरं ध्रुवम्। विद्यार्थी लभते विद्यां, धनार्थी लभते धनं, पुत्रार्थी लभते पुत्रं, मोक्षार्थी लभते गतिम्। जपेत् गणपति स्तोत्रम् षद्भिर्मासे विफलं लभे, संवत्सरेण सिद्धिं च लभते नत्र संशयः। अष्टनं ब्राह्मणं च लिखित्वा यः समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशाय प्रसादता। इति श्री नारद पुराणे संकष्टनाशनम् नाम श्री गणपति स्तोत्रम् संपूर्णम्।
वज्रम कृष्ण पिंगाक्षम गजवक्त्रम चतुर्थकम् लंबोदरम पंचमं च षष्ठम विकटमेव च सप्तमं विघ्नराजेन्द्र दूर्मवर्णं तदाष्टमं नवमं फलचंद्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तो गजाननम् द्वादशेतानि नामानि त्रिसंध्यं यः पठे नरः नाच विघ्नभयं तस्य सर्वसिद्धिकरं ध्रुवम् विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रं मोक्षार्थी लभते गतिं जपेत् गणपति स्तोत्रं षड्भिर्मासे विफलं लभे संवत्सरेण सिद्धिं च लभते नत्र संशयः अष्टनं ब्राह्मणं च लिखित्वा य समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशाय प्रसादता इति श्री नारद पुराणे संकष्टनाशनम् नाम श्री गणपति स्तोत्रम् संपूर्णम्। गजवक्त्रं चतुर्थकम् लंबोदरं पंचमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्र दूर्मवर्णं तदाष्टमं नवमं फलचंद्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तो गजाननम् द्वादशेतानि नामानि त्रिसंध्यं यः पठे नरः नाच विघ्नभयं तस्य सर्वसिद्धिकरं ध्रुवम् विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रं मोक्षार्थी लभते गतिं जपेत् गणपति स्तोत्रं षड्भिर्मासे विफलं लभे संवत्सरेण सिद्धिं च लभते नत्र संशयः अष्टनं ब्राह्मणं च लिखित्वा य समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशाय प्रसादता इति श्री नारद पुराणे संकष्टनाशनम् नाम श्री गणपति स्तोत्रम् संपूर्णम्।
धन्यशिरसा देवं गौरीपुत्रं विनायकं भक्तवासं स्मरे नित्य मयूकामार्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकम् तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकम् लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्र दूर्मवर्णं तदाष्टमम् नवमं फलचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननम् द्वादशेतानि नामानि त्रिसंज्ञं यः पठे नरः च विघ्नभयं तस्य सर्वसिद्धिकरं ध्रुवम् विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रं मोक्षार्थी लभते गतिं जपेत् गणपति स्तोत्रम् षड्भिर्मासे विफलं लभे संवत्सरेण सिद्धिं च लभते नत्र संशयः अष्टनं ब्राह्मणं च लिखित्वाय समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशाय प्रसादता इति श्रीनारदपुराणे संकष्टनाशनम् नाम श्रीगणपतिस्तोत्रं सम्पूर्णम्।